अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरेर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि। त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामसखा रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामसखा रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु। वाराः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामसखा रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि। लभते यः पठेद्ध्रुवाम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामसखा रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरेर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामसखा रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा। कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरेर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनो जितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः शिवध्यानपरो नित्यं शिवपूजापरायणः हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामसखा रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामसखा रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः। अथ श्री शनि स्तोत्रम्। शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। शनिदेवाय नमः। अथ नवग्रह कवचम्। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवाम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहुवपत्या जीववत्सा कवचस्य प्रसादतः। नवग्रहेभ्यो नमः। अथ हनुमत् स्तोत्रम्। ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः। कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः। प्रभञ्जनसुतो वीरः सीताशोकविनाशकः। अक्षहन्ता रामसखा रामकार्यधुरन्धरः। महौषधगिरेर्हारी वानरप्राणदायकः। वागीशतारकश्चैव मैनाकगिरिभञ्जनः। निरञ्जनो जितक्रोधो कदलीवनसंवृतः। ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः। महालिङ्गप्रतिष्ठाता भाष्यकृत् जपतां वरः। शिवध्यानपरो नित्यं शिवपूजापरायणः। हनुमद्देवाय नमः।